उन्मामोदुन्माममन्दममन्दमोदुन्माममन्द माममन्द माममन्द वृषभो वृषभो ममन्द माममन्द वृषभः ममन्द वृषभो वृषभो ममन्द ममन्द वृषभो मरुत्वान् मरुत्वान् वृषभो ममन्द वृषभो मरुत्वान् वृषभो मरुत्वान् मरुत्वान् वृषभो वृषभो मरुत्वान् त्वक्षीयसा त्वक्षीयसा मरुत्वान् वृषभो वृषभो मरुत्वान् त्वक्षीयसा मरुत्वान् त्वक्षीयसा त्वक्षीयसा मरुत्वान् मरुत्वान् त्वक्षीयसा वयसा वयसा त्वक्षीयसा मरुत्वान् मरुत्वान् त्वक्षीयसा वयसा त्वक्षीयसा वयसा वयसा त्वक्षीयसा त्वक्षीयसा वयसा नाधवानं वयसा त्वक्षीयसा त्वक्षीयसा वयसा नाधवानम् वयसा नाधमानं वयसा वयसा नाधमानमिति नाधमानम् घृणे एव छायां छायां घृणे एव छायामारवारवाश्छायां घृणे एव छायामारवाः घृणीवेति घृणे इव छायामारपा आरपाश्छायां छायामारपाशीयाशीयारपाश्छायां छायामारपाशीया अरपाशीयाशीयारपारपाशीया विवासेयं विवासेयमाशीयारपा आरपाशीया विवासेयम् अशीया विवासेयं विवासेयमाशीयाशीया विवासेयं रुद्रस्य रुद्रस्य विवासेयमाशीयाशीया विवासेयं रुद्रस्य आविवासेयम् विवासेयं रुद्रस्य रुद्रस्य विवासेयं विवासेयं रुद्रस्य सुम्नं सुम्नं रुद्रस्य विवासेयं विवासेयं रुद्रस्य सुम्नं रुद्रस्य सुम्नं सुम्नं रुद्रस्य रुद्रस्य सुम्नं सुम्नमिति सुम्नं क्वा अस्यस्य क्वा अक्वा अस्य ते एतेस्य क्वा अक्वा अस्य ते स्यते एतेस्य ते रुद्र रुद्रते स्यस्य ते रुद्र ते रुद्र रुद्रते ते रुद्र मृळयाकुर्मृळयाकू रुद्रते ते रुद्र मृळयाकूः रुद्र मृळयाकुर्मृळयाकू रुद्र रुद्र मृळयाकुर्हस्तो हस्तो मृळयाकू रुद्र रुद्र मृळयाकुर्हस्ताः मृळयाकुर्हस्तो हस्तो मृळयाकुर्मृळयाकुर्हस्तो यो यो हस्तो मृळयाकुर्मृळयाकुर्हस्तो यः हस्तो यो यो हस्तो हस्तो यो अस्त्यस्ति यो हस्तो हस्तो यो अस्ति यो अस्त्यस्ति यो यो अस्ति भेषजो भेषजोऽस्ति यो यो अस्ति भेषजः अस्ति भेषजो भेषजोऽस्ति भेषजो जलाशो जलाशो भेषजोऽस्ति भेषजो जलाशः भेषजो जलाशो जलाशो भेषजो भेषजो जलाशः जलाश इति जलाशः अपभर्तारपसो रपसोपभर्तापभर्तारपसो दैव्यस्य दैव्यस्य रपसोपभर्तापभर्तारपसो दैव्यस्य अपभर्तेत्यपभर्ता रपसो दैव्यस्य दैव्यस्य रपसो रपसो दैव्यस्याभ्या अभिदैव्यस्य रपसो रपसो दैव्यस्याभि दैव्यस्याभ्या अभिदैव्यस्य दैव्यस्याभिनुन्वा अभिदैव्यस्य दैव्यस्याभिनु अभिनुन्वा अभ्या अभिनुमा मान्वा अभ्या अभिनुमा नुमा मानुनुमा वृषभ वृषभ मानुनुमा वृषभ मा वृषभ वृषभ मा वृषभ चक्षमीथाश्चक्षमीथा वृषभ मा वृषभ चक्षमीथाः
वृषभचक्षमीथाश्चक्षमीथा वृषभचक्षमीथाः चक्षमीथा इति चक्षमीथाः प्रबभ्रवे बभ्रवे प्रप्रबभ्रवे वृषभाय वृषभाय बभ्रवे प्रप्रबभ्रवे वृषभाय बभ्रवे वृषभाय वृषभाय बभ्रवे बभ्रवे वृषभाय श्रुतीते श्रुतीते वृषभाय बभ्रवे बभ्रवे वृषभाय श्रुतीते वृषभाय श्रुतीते श्रुतीते वृषभाय वृषभाय श्रुतीते महो महश्रुतीते वृषभाय वृषभाय श्रुतीते महः श्रुतीते महो महश्रुतीते श्रुतीते महो महीं महीं महश्रुतीते श्रुतीते महो महीं महो महीं महीं महो महो महीं सुष्टुतिं सुस्तुतिं महीं महो महो महीं सुष्टुतिं महीं सुष्टुतिं सुस्तुतिं महीं महीं सुष्टुतिमी रजामि रजामि सुस्तुतिं महीं महीं सुष्टुतिमी रजामि सुष्टुतिमी रजामि रजामि सुस्तुतिं सुष्टुतिमी रजामि सुस्तुतिमिति सुस्तुतिं रजामीति रजामि नमस्याकल्मलीकिनं कल्मलीकिनं नमस्य नमस्याकल्मलीकिनं नमोभिः कल्मलीकिनं नमस्य नमस्याकल्मलीकिनं नमोभिः कल्मलीकिनं नमोभिः कल्मलीकिनं कल्मलीकिनं नमोभिर्गृणीमसि गृणीमसि नमोभिः कल्मलीकिनं कल्मलीकिनं नमोभिर्गृणीमसि नमोभिर्गृणीमसि गृणीमसि नमोभिर्नमोभिर्गृणीमसि त्वेषं त्वेषं गृणीमसि नमोभिर्नमोभिर्गृणीमसि त्वेषं नमोभिरिति नमः गृणीमसि त्वेषं त्वेषं गृणीमसि गृणीमसि त्वेषं रुद्रस्य रुद्रस्य त्वेषं गृणीमसि गृणीमसि त्वेषं रुद्रस्य त्वेषं रुद्रस्य रुद्रस्य त्वेषं त्वेषं रुद्रस्य नाम नाम रुद्रस्य त्वेषं त्वेषं रुद्रस्य नाम रुद्रस्य नाम नाम रुद्रस्य रुद्रस्य नाम नामेति नाम स्थिरेभिरङ्गैरङ्गैः स्थिरेभिस्थिरेभिरङ्गैः पुरुरूपः पुरुरूपोऽङ्गैः स्थिरेभिस्थिरेभिरङ्गैः पुरुरूपाः अङ्गैः पुरुरूपः पुरुरूपोऽङ्गैरङ्गैः पुरुरूप उग्र उग्रः पुरुरूपोऽङ्गैरङ्गैः पुरुरूप उग्रः पुरुरूप उग्र उग्रः पुरुरूपः पुरुरूप उग्रो बभ्रुर्बभ्रुरुग्रः पुरुरूपः पुरुरूप उग्रो बभ्रुः पुरुरूप इति पुरुरूपाः उग्रो बभ्रुर्बभ्रुरुग्र उग्रो बभ्रुः शुक्रेभिः शुक्रेभिर्बभ्रुरुग्र उग्रो बभ्रुः शुक्रेभिः बभ्रुः शुक्रेभिः शुक्रेभिर्बभ्रुर्बभ्रुः शुक्रेभिः पिपिषे पिपिषे शुक्रेभिर्बभ्रुर्बभ्रुः शुक्रेभिः पिपिषे शुक्रेभिः पिपिषे पिपिषे शुक्रेभिः शुक्रेभिः पिपिषे हिरण्यैर्हिरण्यैः पिपिषे शुक्रेभिः शुक्रेभिः पिपिषे हिरण्यैः पिपिषे हिरण्यैर्हिरण्यैः पिपिषे पिपिषे हिरण्यैः हिरण्यैरिति हिरण्यैः ईशानादस्यास्येषा अनादीशा अनादस्य भुवनस्य भुवनस्यास्येषा अनादीशा अनादस्य भुवनस्य अस्य भुवनस्य भुवनस्यास्यास्य भुवनस्य भूरेर्भूरेर्भुवनस्यास्यास्य भुवनस्य भूरेः भुवनस्य भूरेर्भूरेर्भुवनस्य भुवनस्य भूरेर्न भूरेर्भुवनस्य भुवनस्य भूरेर्न भूरेर्न भूरेर्भूरेर्न वै वै न भूरेर्भूरेर्न वै न वै वै न वा ऊयोषद्योषधु वै न वा ऊयोषद् वा ऊयोषद्योषधु वै वा ऊयोषद्रुद्राद्रुद्राद्योषधु वै वा ऊयोषद्रुद्रात् ॐ योषद्रुद्राद्रुद्राद्योषद्योषद्रुद्राद सुर्यवसुर्यं रुद्राद्योषद्योषद्रुद्राद सुर्यं रुद्राद सुर्यवसुर्यं रुद्राद्रुद्राद सुर्यं असुर्या अमित्य सुर्यं अर्हन् बिभर्षि बिभर्ष्यर्हन्नर्हन् बिभर्षि साजकानि बिभर्ष्यर्हन्नर्हन् बिभर्षि साजकानि
बिभर्षि साजकानि साजकानि बिभर्षि बिभर्षि साजकानि धन्व धन्व साजकानि बिभर्षि बिभर्षि सायकानि धन्व साजकानि धन्व धन्व साजकानि साजकानि धन्वार्हन्नर्हन् धन्व साजकानि साजकानि धन्वार्हन्ने धन्वार्हन्नर्हन् धन्व धन्वार्हन् निष्कं निष्कमर्हन् धन्व धन्वार्हन् निष्कम् अर्हन् निष्कं निष्कमर्हन्नर्हन् निष्कय्य जतं निष्कमर्हन्नर्हन् निष्कय्य जतम् निष्कय्य जतं निष्कं निष्कय्य जतं विश्वरूपं विश्वरूपं यजतं निष्कय्य जतं विश्वरूपं यजतं विश्वरूपं विश्वरूपं विजतं यजतं विश्वरूपं विश्वरूपमिति विश्वरूपम् अर्हन् निदमिदमर्हन्नर्हन् निदन्दायसे दयस इदमर्हन्नर्हन् निदन्दायसे इदन्दायसे दयस इदमिदन्दायसे विश्वं विश्वं दयस इदमिदन्दायसे विश्वं दयसे विश्वं विश्वं दयसे दयसे विश्वमभ्वमभ्वं विश्वं दयसे दयसे विश्वमभ्वं विश्वमभ्वमभ्वं विश्वं विश्वमभ्वन्दनाभ्वं विश्वं विश्वमभ्वन्द अभ्वन्दनाभ्वमभ्वन्न वै वैनाभ्वमभ्वन्न वै न वै वै नवा ओजी ईयो वै नवा ओजी ईयः वा ओजी ईयो वै वा ओजी ईयो रुद्र रुद्रौजी ईयो वै वा ओजी ईयो रुद्र हर पार्वती पतये हर